गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां
सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तु ते। गौरीं नमस्यामि जगन्मातरं शुभां
सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते। गौरीं नमस्यामि जगन्मातरं शुभां, सौभाग्यं देहि मे नित्यं सौम्यरूपे नमोऽस्तुते।